नमस्कार माझे नाव सौ अनुज्ञा अनिल जोशी ऐकूया कृष्ण विचार आपल्या वाटेला आलेलं काम आनंदाने प्रामाणिकपणे व वेळच्या वेळी पूर्ण करा लक्षात ठेवा देण्यासारखा फक्त पैसाच नसतो तर आपल्याकडे जे आहे ते प्रेमाने शुद्ध मनाने समोरच्याला द्या पहा परमानंद मिळेल ऐकूया भगवद्गीतेचा सोळा त्या त्याआधी या व्हिडिओला लाईक आणि फॉलो नक्की करा ओम श्री परमात्मने गीता अथ श्री श्रीभगवानुवाच अभयम सत्वसंशुद्धीर ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनं दया मार्दवं हीरचापलं तेजहक्षमाधृतिषौ च मद्रोहो नातिमानिता भवन्ति सम्पदन्दैविमभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानै चाभिजातस्य पार्थसम्पदमासुरी दैवीसम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदं दैवी मभिजातोऽसि पाण्डव द्वौ भूतसर्गोलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थमेशृणु प्रवृत्तिं च निवृत्तिं च विदुरासुराः न शौचन्नापि चाचारो न तेषु विद्यते असत्यं प्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं एतान् दृष्टिमवष्टभ्य नष्टात्मानोल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरन् दम्भमानमदान्विताः मोहाद्गृहीत्वा सद्ग्राहान् प्रवर्तन्ते सुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाष्टिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाक् कामक क्रोधपरायणाः ईहन्ते कामभोगार्थमन्यायेनार्थसञ्चयान् इदमद्यमया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योभिजनवानस्मि को न्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधै च संश्रिताः मामात्मपरदेहेशु प्रद्विषन्तोऽभ्यसूयकाः तानहन्द्विषतः क्रूरान् संसारेषु न राधमान् क्षिपाम्यज श्रमशुभा नासुरिष्वेव योनिषु आसुरिन् योनिमापन्ना मूढाजन्मनि जन्मनि मामप्रापैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदन् द्वारन्नाशनमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्र यन्त्यजेत् एतैर्विमुक्तः कौन्तेयस्तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मन श्रेयस्ततो याति पराङ्गतिं यश्शास्त्रविधिमुसृज्य या वर्तते कामकारतः न ससिद्धिमवाप्नोति न सुखं न पराङ्गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः हरये नमः हरये नमः हरये नमः ॐ श्रीकृष्णार्पणमस्तु ही सेवा अशी चालू अखण्ड राम कृष्ण हरी धन्यवाद